नमः सर्वेभ्यः। लघुसिद्धान्तकौमुद्याः अस्मिन् वर्गे सर्वेषां स्वागतम्। येनाक्षरसमाम्नायमधिगम्य महेश्वरात् कृत्स्नं व्याकरणं प्रोक्तं तस्मै पाणिनये नमः। वाक्यकारं वररुचिं भाष्यकारं पतञ्जलिं पाणिनिं सूत्रकारं च प्रणतोऽस्मि मुनित्रयम्। नत्वा सरस्वतीं देवीं शुद्धां गुण्यां करोम्यहं पाणिनीयप्रवेशाय लघुसिद्धान्तकौमुदीम्। इको एणचि एचो यवायावः वान्तो यि प्रत्यये धातोस्तन्निमित्तस्यैव क्षय्यजय्यौ शक्यार्थे क्रय्यस्तदर्थे भय्यप्रवय्ये च छन्दसि एकः पूर्वपरयोः अन्तादिवच्च षत्वतुकोरसिद्धः आद्गुणः वृद्धिरेचि एत्येधत्यूट्सु आटश्च उपसर्गादृतिधातौ वाशुप्यापि शलेः औतोंशसोः एङि पररूपम् ओमाङोश्च उस्य पदान्तात् अतो गुणे अव्यक्तानुकरणस्यात इतौ नाम्रेडितस्यान्त्यस्य तु वा नित्यमाम्रेडितेडाचि अकस्सवर्णे दीर्घः प्रथमयोः पूर्वसवर्णः तस्माच्छसो नः पुंसि नादिचि दीर्घाज्यसि च वाच्छन्दसि अमिपूर्वः सम्प्रसारणाच्च एङः पदान्तादति ङसि ङसोश्च ऋत उत ख्यत्यात् परस्य अतोरोरप्लुतादप्लुते हसि च। लघुसिद्धान्तकौमुद्याः अच्सन्धिप्रकरणे अस्मिन् प्रथम अध्याये अस्माभिः सन्धिद्वयम् अधीयते। यण् सन्धिः, अयादिसन्धिः अथवा यान्तवान्तादेशसन्धिः। तत्र अयवायावः इति आदेशः अनेन विधीयते। एचः स्थाने एचोयवायावः इति सूत्रम्, एचः इति षष्ठी, एचः स्थाने अय् अव् आय् आव् इत्यस्य बहुवचने अयवायावः इति। अत्र अय् इति प्रथमः आदेशः, अतः अयादिसन्धिः इति व्यवहारः अस्ति। य व इति वर्णद्वयम् अन्ते अस्ति आदेशस्य। यान्तः आदेशः वान्तः आदेशः भवति, अतः यान्त वान्त आदेशसन्धिः इत्यपि उच्यते। एचः स्थाने अयवायावः आदेशाः भवन्ति कदा? अचि परे। इको एणचि इत्यतः अचि इति अनुवर्तते। एच् वर्णेभ्यः अज्वर्णे परे एते आदेशाः भवन्ति इति सूत्रार्थः। तत्र कः आदेशः इति निर्णयं कर्तुं काचित् परिभाषा अस्माभिः अधीता। यथासङ्ख्यम् अनुदेशः समानाम् इति। समानाम् अनुदेशः समसम्बन्धी विधिः। यः विधिः समसङ्ख्यायां विद्यमानयोः सम्बन्धम् आश्रित्य प्रवर्तते। यथा चत्वारः स्थानिनः चत्वारः आदेशाः। तत्र यथासङ्ख्यं, संख्याम् अनतिक्रम्य यथासङ्ख्यं, सो अकार्डिंग टू द नंबर और द ऑर्डर, क्रमशः भवति। अतः एकारस्य अय्, ओकारस्य अव्, ऐकारस्य आय्, औकारस्य आव् आदेशः इति निर्णयः जातः। तत्र उदाहरणान्यपि दत्तानि। हरे ए हरये। हरे इत्यत्र एकारः, अचिपरे तस्य अय् आदेशः। विष्णो ए तत्र ओकारः, अचिपरे तस्य अव् इति आदेशः। नै अकः, ऐकारः तस्य आय् इति आदेशः। पौ अकः, औकारस्य आव् आदेशः। एवञ्च हरये विष्णवे नायकः पावकः इति एचोयवायावः इत्यस्य उदाहरणानि इति अस्माभिः ज्ञातम्। अद्य विषयद्वयम् अस्माभिः अधीयते। एकः अत्र अय् अव् आय् आव् इति आदेशं कर्तुम् इदम् एकमेव सूत्रं न।
अन्यत् एकं सूत्रमस्ति, एकं वार्तिकमस्ति यत्र अयमेव सन्धिः इत्युक्ते वयं यण् सन्धिः अयादिसन्धिः इति सन्धिं पृथक् कृत्य पश्यामः चेत् अयादिसन्धेः अन्यदेकं सूत्रमस्ति, वार्तिकं च अस्ति, तदपि वयं पठामः। अपि च यथा यण् सन्धौ यणादेशे कृते तदनन्तरं द्वित्वं कृतं, तथैव यान्तवान्तादेशसन्धिं कृत्वा तदनन्तरम् एकं कार्यं कर्तुं शक्यते, तदपि वयम् अद्य पठामः। आदौ तत्र यान्तवान्तादेशसन्धिविधायकानि अन्यानि शास्त्राणि सूत्रं वा वार्तिकं वा पश्यामः। अग्रिमं सूत्रमेव अस्ति, अत एव अस्माभिः अष्टाध्यायी पठ्यते। इको एणचि एचो यवा यावः वान्तो यि प्रत्यये इति अग्रिमं सूत्रम्। ऊन अशीतितमं सूत्रम् इदं वान्तो यि प्रत्यये इति। तत्र यकारादौ प्रत्यये परे ओदौतोः अव् आव् एतौ स्तः इति सूत्रार्थः। वस्तुतः अत्र अचि इत्यस्य अनुवृत्तिः नास्ति, हि प्रत्यये एचः इति अनुवर्तते। अचि इत्येतत्तु you can please remove the color on achi because achi is not an anuvritti for this sutra. Idamapi vidhi sutram asti yatra av आव आदेश विधानम तत्र वान्तः इति स्पष्टम् उच्यते। पूर्वं किमासीत् यान्त वान्त अय आय अव आव इति उभयमपि आसीत् एचो यवायावः इत्यत्र। अत्र तु वान्तः आदेशः भवति इत्युच्यते। अर्थात् वान्तादेशविधानम् एव अनेन सूत्रेण क्रियते। तत्र सूत्रं पश्यामः। वान्तः हि प्रत्यये इति पदत्रयम् अस्ति, एचः इति अनुवर्तते। क्षम्यताम्, अचि इति नास्ति, एचः इति अनुवर्तते। संहितायाम् इति अधिकारः, संहितायां सत्याम् एचः यि प्रत्यये इति सप्तमी वान्तः भवति इति सम्पूर्णं सूत्रम्। वान्तः यि प्रत्यये इति अस्मिन्नेव सूत्रे अस्ति। एचः इति पूर्वतनसूत्रात् एचो यवायावः इत्यस्माद् अनुवर्तते। संहितायाम् इति तु अधिकारः, संहितायाम् इति सप्तमी, एचः इति षष्ठी पूर्वतनसूत्रात् तदेव अस्ति। यि प्रत्यये इति उभयमपि सप्तमी एकवचनम्। य इत्यस्य सप्तमी विभक्तौ एकवचने यि इति भवति। प्रत्यय इति प्रातिपदिकस्य सप्तमी एकवचने प्रत्यये इति भवति। यि प्रत्यये। वान्तः इति प्रथमा विभक्तिः वान्त, व अन्ते यस्य सः वान्तः, वान्त इत्यस्य प्रथमा विभक्तौ एकवचनान्तं रूपम्। कः अर्थः? एचः स्थाने वान्तः आदेशः भवति यि प्रत्यये परे इति सूत्रार्थः भवति। एचः स्थाने इति षष्ठी, वान्तः आदेशः इति प्रथमा, तत्र यि प्रत्यये परे इति सप्तमी विभक्तिः अस्ति। तत्र कः अर्थः? संहितायां सत्याम् एचः स्थाने, तत्र एचः इति अनुवर्तते, किन्तु सर्वेषाम् एचाम् अनेन सूत्रेण आदेशः न भवति। वान्तः आदेशः इत्युक्ते तत्र पूर्वतनसूत्रे एचो यवायावः इत्यत्र वान्तस्य आदेशस्य यः स्थानी स एव स्थानी अत्रापि स्वीक्रियते। सो पूर्वसूत्रे वान्तयोः नाम अव् आव् एतयोः
ओकार औकारौ एव स्थानिनौ अतः अत्रापि ओकार औकारयोः स्थाने अव् आव् आदेशः भवति इत्येव सूत्रार्थः। तत्र महाभाष्ये बहुधा तत्र चर्चा क्रियते। सर्वेषां भवेद्वा केवलम् ओकार औकाराणां वा इति। तत्र केन कारणेन निर्णयः कथं क्रियते इत्यादि यदा वयं प्रौढग्रन्थान् पठामः तदा जानीमः। इदानीं तु सूत्रस्य अर्थः ज्ञातव्यः। ओकार औकारयोः स्थाने अव् आव् आदेशः भवति। यथा पूर्वतनसूत्रे ओकारस्य अव् औकारस्य आव् एवम् अत्रापि ओकारस्य अव् औकारस्य आव् आदेशः भवति। कदा भवति इति यत् निमित्तमस्ति तत्तु अत्र परिवर्तितमस्ति यि प्रत्यये। यि इति प्रत्ययस्य विशेषणं भवति यकारादौ प्रत्यये परे इत्यर्थः। यदा ओकारस्य औकारस्य वा यकारादि प्रत्ययः परः भवति तदा अव् आव् इत्येतौ आदेशौ भवतः इति सूत्रार्थः। ओकार औकारयोः यकारादि प्रत्यये परे क्रमेण अव् आव् आदेशौ भवतः संहितायां विषये इति सूत्रस्य अर्थः। उदाहरणं पश्यामः। गो शब्दः यत् इति प्रत्ययः। य इति गोः विकारः अथवा गोः आगतः। The things which we get from a cow is called as गव्य इति अन्ते ज्ञायते। सः तद्धित प्रत्ययः अस्ति। य इति यत् प्रत्ययः। गो and य। तत्र गो इत्यत्र ओकारः अस्ति। य इत्यत्र यकारः अकारः। अयं प्रत्ययः यकारादि प्रत्ययः। अत्र एचो यवायावः इति न प्रवर्तते। किमर्थम्? अच् वर्णः नास्ति। अतः विशिष्य इदं सूत्रं कृतमस्ति पाणिनिना। ओकार औकारयोः यकारादौ प्रत्यये परे अव् आव् एतौ आदेशौ भवतः। सो यकारादि प्रत्ययः ओकारस्य स्थाने अव् इति आदेशः। गव् य गव्य पञ्चगव्यम् इति बहु प्रसिद्धमस्ति। गोः प्राप्तानि वस्तूनि बहुधा उपयुज्यन्ते अस्माभिः। तत्र गव्य इति शब्दस्य निष्पत्तिः एवं भवति। गो शब्दात् यत् इति प्रत्ययः। तत्र ओकारस्य अवादेशः सूत्रमस्ति वान्तो यि प्रत्यये इति। एवमेव अत्र गोः गव्य इत्यत्र गोः विकारः। विकार is just a transformation, something which is transformed from a cow, say like a milk or the other things, they are called as gavya. एवं नौ इति प्रातिपदिकं तस्मादपि यत् इति तद्धित प्रत्ययः क्रियते। नाव्यं नावा तार्यं नाव्यम् इति। अर्थात् यत् जलं नौकया तरीतुं शक्यते तज्जलं नाव्यम् इत्युच्यते। नाविगेबल इति आङ्ग्लभाषया यदुच्यते। क्वचित् तु जलम् अत्यन्तं गाढं भवति यत्र नौकया गन्तुं न शक्यते। विशिष्य तस्मिन् काले। अस्मिन् काले तु प्रायः बहु बृहत्यः नौकाः सन्ति यत्र महासमुद्रेषु अपि गन्तुं शक्यं स्यात्। किन्तु सामान्यतः लघ्वी नौका अस्ति चेत् तत्र जलं यत्र बहु प्रवाहयुक्तम् अस्ति अथवा तत्र आवर्तादिकं वर्ल्पूल् इत्यादिकम् अस्ति यत्र नौकया तरीतुं न शक्यते तत्तु अनाव्यं भवति। नावातार्यं नाव्यम् इति नौ शब्दात् यत् प्रत्ययः। अत्रापि वान्तो यि प्रत्यये इति सूत्रेण आव् आदेशः भवति। नाव्य
इति भवति। गव्यं नाव्यम् इति अस्य सूत्रस्य उदाहरणम्। अत्र प्रत्यये विशिष्य इदं कार्यम् उच्यते। कुत्र कुत्र अयं प्रत्ययः भवति इत्यादि वयं यदा तद्धितान् पठामः तदा जानीमः। इदानीं तु परिचयार्थम् एवं कांश्चन शब्दान् एव जानीमः। अभ्यासे इतोपि केचन शब्दाः सन्ति, बट दिस् इस् नाट् ए वेरी वैड्ली एक्स्टेंडेबल सूत्र। यथा इको एणचि एचो यवायावः इत्यादीनां सहस्रशः उदाहरणानि लभ्यन्ते, भाषायां सर्वत्र भवन्ति, किन्तु अत्र अस्य सूत्रस्य उदाहरणानि अधिकानि न भवन्ति। यतोहि तत्र विशिष्य यकारादि प्रत्ययः, तत्रापि ततः पूर्वम् ओकारः उकारः इत्यादि बहु विरलतया एव भवति। एतदपि वदामि, व्याकरणे विरलम् अथवा बहु उपयुक्तम् इति किमपि नास्ति। पाणिनि does not make a distinction between very popular prayogas or rare prayogas. The only distinction in Panini is general and specific or exception. He even goes to the extent of creating a sutra for a single word. भाषायां यद्यत् पदम् उपयुज्यते तस्य सर्वस्यापि काचित् परिधिः कल्पनीयः इति मनसि कृत्वा एव पाणिनिना व्याकरणं निर्मितम्। अतः प्रश्नः न प्रष्टव्यः, किमर्थम् एकमेव उदाहरणम् अस्ति चेत् किमर्थं सूत्रम्? एकं वा उदाहरणम् अस्ति चेत् सूत्रं सार्थकम्। एनी सूत्र इस् कन्सिडर्ड it's useful as long as there is a single example. So there is no sutra which has no example, but even if it has only one example, it is absolutely fine in Vyakarana. Vyakarana, Paniniya Vyakaranam kevalam prasidhanam shabdanam nishpatyartham nasti. Ataha etadrisha sutrani api bhavanti yatra udaharanani nyunani bhavanti. Tatra अस्माभिः एवं भेदः कल्पयितुं न शक्यते। इत्युक्ते बहूनि उदाहरणानि न सन्ति तर्हि सूत्रं मास्तु इति न वक्तव्यं, सूत्रं किमर्थम् इत्यपि न प्रष्टव्यम्। एकम् उदाहरणं प्रदर्श्यते चेत् सूत्रं सार्थकम् इत्येव सर्वत्र व्याकरणे। अग्रिममेव उदाहरणम् अस्ति, यत्र सूत्रं न किन्तु एकं वार्तिकम् एकस्यैव शब्दस्य निष्पादनार्थं निर्मितमस्ति। तत्र अध्वपरिमाणे च इति वार्तिकम् अस्ति। तत्र वान्तो यि प्रत्यये इति सूत्रं, सूत्रे तत्र वार्तिकद्वयं दृश्यते। वयं महाभाष्यं पश्यामः चेत् तत्र सूत्रस्य चर्चा क्रियते। अनन्तरं कदाचित् सूत्रे अपरामृष्टं शब्दं बोधयितुं वार्तिककारः कांश्चन नियमान् बोधयति। तत्र वार्तिकद्वयम् अस्ति। गोर्यूतौ छन्दस्युपसङ्ख्यानम् अध्वपरिमाणे च इति वार्तिकद्वयम् अस्ति। तत्र अध्वपरिमाणे च इत्येव वार्तिकं लघुसिद्धान्तकौमुद्यां स्वीक्रियते। यतोहि गोर्यूतौ छन्दसि, छन्दशब्दः सूत्रेषु वा वार्तिकेषु वा वेदं बोधयति। The chandas in any sutra or any vartika is not the anushtup, shikharini, shardula vikredita ityadi vrittanam vishaye yat chandah iti vadamah tat na. Chandas shabdah sutreshu vartikeshu va vedam bodhayati. वैदिकप्रयोगे एव किमपि सूत्रं वार्तिकं वा प्रवर्तते चेत् तत्र छन्दसि इति उपयुज्यते। अतः गोर्यूतौ छन्दस्युपसङ्ख्यानम् इति वार्तिकं केवलं वैदिकप्रयोगाणां विषये एव। लघुसिद्धान्तकौमुद्यां वैदिकप्रयोगाणां विषये नोच्यते। सिद्धान्तकौमुद्यां सर्वाणि सूत्राणि सन्ति, तत्र वैदिकप्रकरणस्यापि समावेशः अस्ति। लघुसिद्धान्तकौमुद्यां केवल वैदिकसूत्राणां व्याख्यानं न क्रियते, अतः तत् वार्तिकम् अत्र नास्ति। अग्रिमं वार्तिकम् अस्ति अध्वपरिमाणे च। तत्र
सूत्रे यः वान्तः इति शब्दः सः स्वीक्रियते। गोर्यूतौ इति पूर्वतनवार्तिके यत् पदद्वयं तदपि अनुवर्तते अस्मिन् वार्तिके। गव्यूतिः इति एकः एव शब्दः अस्य वार्तिकस्य उदाहरणं भवति। कः अर्थः वार्तिकस्य? गोः यूतौ, गोः इति षष्ठी विभक्तिः, यूतौ इति सप्तमी विभक्तिः। अतः यत्र गो शब्दः अस्ति तथा च अग्रे यूति इति शब्दः अस्ति। गो शब्दः अस्ति, यूति शब्दः अस्ति, तत्र वान्तः आदेशः कः? ओकारस्य वान्तः आदेशः सर्वदा अव्, अतः गव् यूति गव्यूति इति शब्दः अनेन वार्तिकेन सिद्ध्यति। गो शब्दस्य वान्तः आदेशः भवति यूति शब्दे परे। गोः यूतौ वान्तः भवति। कदा भवति इति चेत् अध्वपरिमाणे। अध्वपरिमाणं नाम मार्गस्य गणना, a measure of distance. अध्वा अथवा मार्गः इति, so it is a measure of distance. So when go shabda is followed by yuti shabda and it means a distance, okay, तदा तत्र अवादेशः भवति। गव्यूतिः इति शब्दः निष्पाद्यते इति वार्तिकस्य अर्थः। तत्र यूति शब्दे परे गो शब्दस्य वान्तादेशः भवति, तदा गव्यूतिः इति शब्दः सिद्ध्यति। कः अर्थः गव्यूति शब्दस्य इति चेत् तत्र गो यूतिः गव्यूतिः, तत्र भारतीय मार्ग मेजरमेंट टर्म्स इत्यत्र बहूनि पदानि सन्ति। प्रायः योजनम् इति पदं बहु प्रसिद्धं। तत्र शतयोजन विस्तीर्णं पुप्लुवे लवणार्णवम् इति रामायणे शतयोजनम् इति प्रसिद्धमस्ति। तथा बहूनि पदानि सन्ति। दण्डः, हस्तः, दण्डः, इट स्टार्ट्स विथ हस्तः, नॉट इवन स्टार्ट बट तथा अस्ति। हस्तः इत्युक्ते एतावत् एकस्य हस्तस्य, ततः दण्डः, क्रोशः इत्यादि बहवः शब्दाः सन्ति। तत्र क्रोशद्वयं गव्यूतिः, गव्यूतिद्वयं योजनम्। सो गव्यूति इज 1/2 of a योजन। तत् अद्यतन परिमाणे कियद् भवति इति पश्यामः चेत् approximately 4.5 miles, which is 7.3 kilometers इति वदन्ति। तत्रापि मतभेदाः सन्ति। पुरातन शब्दानाम् अद्यतन परिमाणेन सह तुलना यदा क्रियते तत्र मतभेदाः सन्ति, किन्तु सामान्यतः कोशेषु एवं दीयते। क्रोशद्वयं गव्यूतिः। सो क्रोश is around 2.25 miles. So Gavyuti is 4.5 miles. Yojana is 9 miles. That is a general standard. Tena Gavyutihi ityasya parimanam etavad bhavati. Evam yada evam marga parimanarthe ayam shabdaha upayujyate tada avadeshaha. Yuti shabdasya वस्तुतः भिन्नाः अर्थाः सन्ति वेदे लोके च। कदाचित् तु गोः क्रन्दनम् इत्यर्थे अपि भवति, जस्ट द क्रै ऑफ ए कौ। सो तस्मिन् अर्थे अवादेशः न भवति। यदा अध्वपरिमाणं मार्गस्य द डिस्टेंस इत्यर्थे प्रयोगः अस्ति तदा एव अवादेशः भवति इति वार्तिकस्य अर्थः। गव्यूति शब्दः सिद्ध्यति। इदम् एकमेव उदाहरणम्, अन्यत् किमपि उदाहरणं नास्ति। Because both the पूर्वपद, that is the left and the right, are fixed. गो शब्दः भवेत्, यूति शब्दः भवेत्, तत्र अवादेशः भवति इत्येव अर्थः। अस्तु,
एवञ्च अस्माभिः इदानीम् एकं सूत्रम् एकं वार्तिकं दृष्टम्। अयादिसन्धेः प्रधानं सूत्रमस्ति एचोऽयवायावः इति। एचः अचिपरे अयवायावः आदेशाः भवन्ति। तत्र विशिष्य ओकारः औकारः वा अस्ति, अग्रे यकारादि प्रत्ययः अस्ति चेत् तत्र वान्तो इ प्रत्यये इत्यनेन वान्तः आदेशः भवति। विशिष्य गोशब्दस्य युतिशब्दे परे मार्गस्य परिमाणम् इत्यर्थः यत्र बोध्यते तत्र अध्वपरिमाणे च इति वार्तिकेन अवादेशः भवति। एतयोः द्वयोः शास्त्रयोः उदाहरणानि परिमितानि सन्ति, अधिकानि न भवन्ति। एचोऽयवायावः इति तु बहुत्र प्रवर्तते. So there are actually 3 rules which can give ayadi sandhi. For yan sandhi there is only one rule. Iko yanachi ityekam sutram yan sandhi vidhayakam. Ayadi sandhi vidhayakam tu सूत्रद्वयम् एकं वार्तिकं च अस्ति अत्र इत्युक्ते लघुसिद्धान्तकौमुद्यां। वस्तुतः इतोपि सूत्राणि सन्ति. So if we look at the original list of the अष्टाध्यायी, तत्र वस्तुतः एचो अयवायावः इत्यारभ्य भय्यप्रवय्ये च छन्दसि इति 6 सूत्राणि अपि यान्तवान्तादेश सम्बद्धानि एव. All 6 rules are related to यान्तवान्त आदेश. तत्र वान्तो इ प्रत्यये धातोस्तन्निमित्तस्यैव इति सूत्रद्वये वान्तः आदेशः दीयते. तदनन्तरं पदानि एव दीयन्ते यत्र अयादेशः कृतः अस्ति. क्षय्य, जय्य, क्रय्य, भय्य, प्रवय्य इति 5 पदानि रेडिमेड पदानि दीयन्ते यत्र अयादेशः कृतः अस्ति. एवं 6 सूत्राणि अपि तत्र यान्तवान्तादेश सम्बद्धान्येव. लघुसिद्धान्तकौमुद्यां सूत्रद्वयं दृष्टमस्ति. अग्रे अन्येषां सूत्राणां व्याख्यानं यथा प्रसङ्गं क्रियते. Okay. So as I have told, Laghu Kaumudi is not covering all the sutras of Ashtadhyayi. We have only seen samplers. Okay. अत्र एकः अंशः समाप्तः. प्रश्नाः एतद्विषये एव सन्ति चेत् पृच्छन्तु, तदनन्तरम् अग्रे वक्ष्यामि. तत्र किमर्थम् अत्र गो इत्यस्य कः सम्बन्धः गव्यूतिशब्दे इति पृच्छ्यते. तत्र द्वेधा समाधानं भिन्नेषु दृश्यते. See, first thing, रूढि शब्दः. तत्र यथा कुशलः इत्यस्ति शब्दः. कुशल शब्दस्य वस्तुतः कः अर्थः आसीत् इति चेत् कुशान् लाति. He who can cut kusha grass without cutting himself. Kusha grass is very sharp. तस्य कर्तने बहु स्किल अपेक्षते. अतः कुशलः, यः तत् कर्तुं समर्थः सः कुशलः इत्युच्यते. किन्तु इदानीं तु सः अर्थः नास्ति. कौशलं, कुशल इति तु he who is skilled or capable इत्येव अर्थे प्रयुज्यते. एतत् अस्माभिः रूढिः इत्युच्यते. So there may be an origin, but that origin is no longer valid. एवमेव इदानीं तु गव्यूति शब्दस्य किञ्चित् परिमाणविशेषः इत्येव अर्थः. मूलं किं स्यात् इति यदा विचारः क्रियते तदा द्वेधा दृश्यते. एकं तु शब्दः. गौः अम्बा इति शब्दं करोति चेत् सः शब्दः यावत् दूरं प्राप्नोति स शब्दः गव्यूति शब्दवाच्यः इति कदाचित् वदन्ति. अन्यत्र कुत्रापि पठितं यत् तदा गवां चरणार्थं for the grazing of cows कदाचित् तत्र स्थलं निर्दिश्यमानमासीत् which is around with a perimeter or a radius of around that this one. अतः तस्मादपि आगतं स्यात् इति. किन्तु तत्र न ज्ञायते. इदानीं तु तदाधारेण तु अस्माभिः किमपि न क्रियते.
गव्यूति इत्यस्य परिमाणविशेषः इत्येव अर्थः स्वीक्रियते। अवादेशः न भवति चेत् गोयूतिः, समासः क्रियते चेत् गोयूतिः इत्येव शब्दः स्यात्। यत्र अवादेशः नास्ति, यदि अध्वपरिमाणं नोच्यते केवलं धेन्वाः शब्दः इत्यर्थः स्वीक्रियते तत्र। अत्र यूति शब्दः प्रत्ययः नास्ति, अत एव वान्तो यि प्रत्यये इति सूत्रेण अत्र अवादेशः न प्राप्नोति। यूति इति प्रत्ययः न, सः पृथक् शब्दः। यकारादि प्रत्ययाः कथं ज्ञायन्ते? तत्र तस्य प्रकरणस्य अध्ययनेन, कृदन्तानां तद्धितान्तानां वा अध्ययनेन ज्ञायन्ते। अस्तु, अन्ये केचन प्रश्नाः सन्ति, येषाम् उत्तरं मया पूर्वमेव दत्तमस्ति वर्गे। कृपया स्लैड्स् पश्यन्तु, पुनः शृण्वन्तु। अन्येषां प्रश्नानाम् अहम् उत्तरं दास्यामि। जस्ट टू इन्फॉर्म, गतवर्गपर्यन्तं ये प्रश्नाः पृष्टाः मया वर्गे उत्तरं न दत्तं, तेषाम् अपडेट कृतमस्ति तत्र एक्सेल शीट मध्ये, अतः तत्र पश्यन्तु। अस्मिन् वर्गे अपि ये प्रश्नाः सन्ति तेषाम् उत्तरं दास्यामि। इदानीम् अग्रिमं बहु मुख्यमस्ति, बहुधा प्रयोगे दृश्यते, अतः किञ्चित् अवधानं यच्छन्तु। अयादिसन्धेः अनन्तरं यथा यण् सन्धिं कृत्वा तदनन्तरं अनचिच इत्यनेन द्वित्वं कृतं, एवमेव अयादिसन्धेः अनन्तरं विशिष्य यत्र पदान्तस्य एचः अयादि आदेशः क्रियते। यथा हरे इति शब्दः, अत्र संबोधन प्रथमा विभक्तौ हे हरे इति एकं पदम्। इह, इह नाम अत्र, अत्र किं भवति? एचः अचिपरे हरय इह इति भवति। यथा हरे ए इत्यत्र हरये इति भवति, एवम् अत्रापि हरयिह, हरय इह इति भवति। एवं विष्णो, हे विष्णो एहि इति स्थिते अत्र अव् इति आदेशः भवति, विष्णव एहि। तस्मै इदं, तस्मै इति भिन्नं पदम्, इदम् इति ऐकारस्य आयादेशे तस्माय इदं। तौ अत्र औकारस्य आव् आदेशः क्रियते, ताव अत्र। एवं यत्र यत्र वयं पदान्ते, स्मरन्तु यदा एचोयवायावः इत्यस्य उदाहरणं दत्तं तत्र पदान्तं न दत्तम्। all those examples were a single word. हरये विष्णवे नायकः पावकः इति एकपदे एव उदाहरणानि दत्तानि। द्वयोः पदयोः मध्ये यदा यान्तादेशः वान्तादेशः वा क्रियते तदा अन्यत् एकं सूत्रं प्रवर्तते, तत् सूत्रमस्ति लोपशाकल्यस्य इति। लोपः शाकल्यस्य इति सूत्रम् अष्टमाध्याये तृतीयपादे ऊनविंशम् इदं सूत्रम्। Please note the number. The number is very very significant for लोपशाकल्यस्य। किमर्थम् इति अग्रिमवर्गे एव ज्ञायते, किन्तु तत्र संख्यायाः बहु महत्वम् अस्ति। लोपशाकल्यस्य इति सूत्रं पदस्य इति अधिकारः, पूर्वत्रासिद्धम् इत्यधिकारः, संहितायाम् इत्यधिकारः, अधिकारत्रयम् अत्र अस्ति। पूर्वतनसूत्रं पश्यामः चेत् अपूर्वस्य इति पदम् अनुवर्तते। एतत् सूत्रद्वयम् अस्माभिः नाधीतं, किन्तु ततः अपूर्वस्य अशि व्योः इति पदत्रयम् अनुवर्तते। लोपः शाकल्यस्य इति पदद्वयम् अत्रैव सूत्रे अस्ति। सूत्रार्थः एवमस्ति, अवर्णपूर्वयोः पदान्तयोः यवयोः लोपः वा अशिपरे।
कथम् अयमर्थः इति अग्रे पश्यामः। इदं विधिसूत्रमस्ति यवयोः लोपविधानं। व्योः नाम वकार यकारयोः लोपः अनेन सूत्रेण विधीयते। यवयोः लोपः कदा भवति इति चेत् तत्र व्योः अपूर्वस्य अशि इति पदत्रयम् अनुवर्तते, पदस्य इति अधिकारः अस्ति। सो इदम् अधिकारद्वयम् इदानीं पार्श्वे स्थापयामः। संहितायां सत्याम् इति पदस्य अपूर्वयोः व्योः, अपूर्वस्य इति अस्ति, तत्र व्योः इत्यत्र द्विवचनम् अस्ति इत्यतः अपूर्वयोः व्योः। अशि लोपः शाकल्यस्य, पूर्वत्र असिद्धम् इति सम्पूर्णं सूत्रम्। संहितायाम् इति सप्तमी विभक्तिः एकवचनं, पदस्य, पद इत्यस्य षष्ठी विभक्तौ एकवचनम्, अपूर्वयोः इत्यत्र षष्ठी विभक्तौ द्विवचनं, व्योः इत्यपि षष्ठी विभक्तौ द्विवचनं। व्य इति प्रातिपदिकं, व य व्य वकारः यकारः इत्यर्थः। यथा इ प्रत्यये इत्यत्र य इत्युक्ते यकारः, एवं व्य इत्यत्र वकारः यकारः, तयोः षष्ठी द्विवचनं, अशि इत्यत्र सप्तमी एकवचनं, लोपः इति प्रथमा। किं विधीयते? लोपः विधीयते। कस्य लोपः भवति? व्योः वकार यकारयोः लोपः भवति। कदा भवति? अशि परे भवति। एतावद्वा, एतावदस्माभिः यदधीतं एतावद्वा सरलतया अवगन्तव्यम्. So by this time you should be able to easily understand at least this much. अन्यदस्ति तत् किम् इति पश्यामः, किन्तु यकारवकारयोः लोपः भवति अशि परे। अश् इति प्रत्याहारः। अच् हयवरट् लण् यमगणनं झभञ् घडदश् जबगडदश्, हश्, अच् प्लस् हश् योजयामः चेत् अश् प्रत्याहारः। अश् प्रत्याहारः अस्ति चेत् एतयोः लोपः भवति इत्युच्यते। तत्र व्योः इत्यस्य विशेषणद्वयम् अस्ति, पदस्य अपूर्वयोः इति। पदस्य नाम पदस्य अन्ते यदा वकार यकारौ स्तः, अपूर्वयोः, so when preceded by akara, so अपूर्वयोः व्योः, अकारः यत्र पूर्वम् अस्ति तयोः व्योः वकार यकारयोः अशि परे लोपः भवति इत्यर्थः। So पदान्तयोः व्योः, so vakara or yakara at the end of a pada, किं भवति? लोपः भवति। पुनः कीदृशौ तौ? अपूर्वयोः, अवर्णः पूर्वम् अस्ति, दट् इस् यकारः अस्ति अथवा वकारः अस्ति, एतौ पदान्ते स्तः, अपि च एतयोः पूर्वम् अकारः अस्ति अथवा आकारः अस्ति, ह्रस्वः वा दीर्घः वा। सो अय आय, अव आव, सर्वत्रापि किमस्ति? अपूर्वः यकारः वकारः वा अस्ति। तादृशस्य यकारस्य वकारस्य च लोपः भवति। कदा भवति? अशि परे भवति। अश् इत्युक्ते अच् हश् उभयम् अस्ति, अशि परे लोपः भवति इति सूत्रस्य अर्थः लोपशाकल्यस्य इत्यस्य। यकारः वकारः, so what is required for this? य or v at the end of a pada. यकारः वकारः पदान्ते भवेत्, यकारात् वकारात् पूर्वम् अकारः भवेत्, ह्रस्वः वा दीर्घः वा अकारः भवेत्, अग्रे अश् वर्णः भवेत्। तत्र
एतयोः यकारवकारयोः लोपः भवति इति सूत्रेण उच्यते। अन्यदेकं पदमस्ति सूत्रे शाकल्यस्य इति। कः अर्थः? शाकल्यः इति पाणिनेः पूर्वतनः कश्चित् वैयाकरणः। यथा अस्माभिः पीठिकाभागे एव ज्ञातं, पाणिनिः प्रथमः वैयाकरणः न। पाणिनेः पूर्वमपि बहवः वैयाकरणाः आसन्। पाणिनिः सूत्रेषु दशाधिकानां वैयाकरणानां नाम विशिष्य निर्दिशति। तेषु एकः शाकल्यः। यदा सूत्रे कस्यचित् पूर्वतन वैयाकरणस्य नाम निर्दिश्यते तत्र व्याकरणे द्वेधा भवति। पूर्वतन वैयाकरणानाम् उल्लेखः यत्र अस्ति तत्र प्राधान्येन विकल्पार्थम्, ऑप्शनल, according to Shakalya there is lopa, according to some other grammarians there is no lopa. So basically there is an option ityarthe बहुत्र पाणिनिना पूर्वतन वैयाकरणानां नाम निर्दिश्यते। शाकल्यस्य मते लोपः भवति, अन्येषां वैयाकरणानां मते लोपः न भवति, उभयं मम सम्मतम् इति पाणिनिः बोधयति। So it indicates an optional application. सामान्यतः इदमेव दृश्यते। कदाचित् तु पूजार्थं, पूजार्थं नाम to just show respect, like इदानीं वयं कमपि कस्यचित् विषये वदामः, तस्य प्रथमः यः प्रवक्ता तस्य नाम स्वीकृत्य अस्माभिः तत्र गौरवं प्रदर्श्यते। यथा सर्वत्र इदानीं वैज्ञानिकसंशोधनादिषु यः तस्य अन्वेषणं कृतवान् तस्य नाम गौरवद्योतनार्थं स्वीक्रियते। एवमेव कदाचित् विकल्पः न भवति। Rather than saying an option, Panini is just mentioning a name to show respect. So those are actually fewer cases. In most of the cases, yatra पूर्वतन वैयाकरणानां नाम बोध्यते तत्र विकल्पः इत्येव। विकल्पार्थं वा पूजार्थं वा इति व्याख्यानादिकं वृत्तिं दृष्ट्वा भाष्यादिकं दृष्ट्वा अस्माभिः ज्ञायते। अत्र तु विकल्पः एव। अर्थात् शाकल्यस्य मते लोपः भवति, अन्येषां मते लोपः न भवति। यथा अनचिच इति द्वित्वं वैकल्पिकं भवति, एवमेव लोपशाकल्यस्य इति लोपः अपि वैकल्पिकः। इट इज एन ऑप्शनल डिलीशन। अतएव सूत्रार्थः कः दत्तः? अवर्णपूर्वयोः पदान्तयोः यवयोः वा लोपः अशिपरे विकल्पेन लोपः भवति इति सूत्रस्य अर्थः। संहितायां सत्याम् अपूर्वयोः, तत्र अपूर्व इत्युक्ते अह, अकारः पूर्वः यस्मात् सः इत्येव विग्रहः। न पूर्वः अपूर्वः इति नै समासः न, तदपि व्याख्यानबलात् ज्ञायते। अवर्णपूर्वयोः, वेर् it is preceded by akara ityarthah। पदान्तयोः व्योः, पदस्य अन्ते, पदं नाम सुप्तिङन्तं पदं, पदान्तयोः वकार यकारयोः अशिपरे, अश् इति प्रत्याहारः। सर्वे अज्वर्णाः हश्वर्णाः तत्र भवन्ति, तेषां लोपः भवति शाकल्यस्य मते, अर्थात् विकल्पेन लोपः भवति। अवर्णपूर्वयोः पदान्तयोः वकार यकारयोः विकल्पेन लोपः भवति अशिपरे इति सूत्रार्थः। इदानीम् अत्र हरे इह एचोयवायावः इत्यनेन अस्माभिः अयादेशः कृतः। हरय इह, अत्र हरय इति पदम् अस्ति, पदान्ते यकारः अस्ति, अवर्णपूर्वः। So य is preceded by akara, अग्रे इकारः अस्ति यः अश् प्रत्याहारे अन्तर्भवति, तस्य यकारस्य लोपः भवति। लोपः भवति चेत् हर
इह यकारस्य लोपे हर इह इति रूपम् विकल्पेन लोपः न भवति चेत् हर इह इत्यपि रूपं भवति यत्र यत्र पदान्तस्य एचः अयाद्यादेशः क्रियते तत्र सर्वत्रापि लोपशाकल्यस्य इत्यस्य अवकाशः निश्चयेन भवति किमर्थं पदान्तत्वम् अस्ति पदस्य अन्ते यान्तः अथवा वान्तः आदेशः अतः यकारः वकारः भवत्येव तस्मात् पूर्वं किं भवति अय आय अव आव सर्वत्र अकारः अस्त्येव अग्रे किं भवति अच् वर्णः भवति अच् वर्णः अश् वर्णे अन्तर्भवति सो फॉर यान्तवान्तादेश टू अकर what do we have an ekarasya अथवा एचः अचि परे so अश् वर्णः अस्त्येव अतः यत्र यत्र पदान्तस्य एचः अयाद्यादेशः क्रियते तत्र रूपद्वयं भवति हर इह यकारस्य लोपे हर इह इति रूपं लोपः न भवति चेत् हर इह इति रूपम् एवं विष्णो एहि अवादेशः क्रियते विष्णव एहि तत्र वकारस्य लोपे विष्ण एहि विष्णवेहि इति रूपद्वयं भवति तस्मै इदं तस्माय इदम् आयादेशः तत्र यकारस्य लोपे तस्मा इदम् अथवा तस्मायिदम् तौ अत्र ताव अत्र वकारस्य लोपे कृते ता अत्र नो चेत् तावत्र इति रूपद्वयमपि शुद्धमेव both forms are correct the sutra for yakara vakara lopa is lopa shakalyasya so ay av ay av plus ach this is what we get after applying echoyavayavah right achi pare ay av ay av sarvatra yakarah vakarah asti ततः पूर्वम् अकारः आकारो वा अस्ति अतः द्वयोः पदयोः मध्ये यान्तवान्तादेशसन्धिः क्रियते चेत् सर्वदापि लोपशाकल्यस्य इत्यस्य अवकाशः भवति तदर्थमेव तत्र आदौ उदाहरणे हरये विष्णवे नायकः पावकः इति यत्र लोपस्य सम्भवः नास्ति तादृशमेव उदाहरणं दीयते व्याकरणशास्त्रे ओके तत्र बहूनि उदाहरणानि अयं लोपः वस्तुतः साहित्ये बहुत्र दृश्यते even though both forms are possible प्रायेण लोपं कृत्वा एव प्रयोगः दृश्यते except for the औकार तावत्र उभाविह इत्यादिषु औकारस्य आवादेशं विहाय प्रायेण काव्येषु लोपं कृत्वा एव प्रयोगः क्रियते विकारहेतौ सति विक्रियन्ते येषान्न चेतांसि तयेव धीराः इति कुमारसम्भवस्य प्रसिद्धः श्लोकः ते एव त एव तत्र ते एव इति स्थिते तय एव इति एचोयवायावः इति अयादेशः यकारस्य लोपे त एव इति रूपं भवति ते एव सो इट इज अ टू स्टेप आदौ एचोयवायावः इत्यनेन अयादेशः ततः लोपशाकल्यस्य इत्यनेन यकारस्य लोपः तैत्तिरीयोपनिषदि बहु प्रसिद्धमस्ति भृगुवल्यां तस्मा एतत् प्रोवाच अधीहि भगवो ब्रह्मेति तस्मा एतत् प्रोवाच सो तस्मै एतत् तत्र एचोयवायावः इति आयादेशे कृते तस्मायेतत् तत्र लोपे कृते तस्मा एतत्
भगवद्गीतायामपि बहुत्र दृश्यते। न योत्स्य इति गोविन्दम् उक्त्वा तूष्णीं बभूवः। योत्स्य इति, योत्स्ये इति योत्स्ये युद्धं करिष्यामि। युध धातोः लृट्लकारे उत्तमपुरुषे एकवचनम्। अहं न योत्स्ये, अहं युद्धं न करिष्यामि इति। योत्स्ये इति तत्र अयादेशः यकारस्य लोपे योत्स्य इति। नानवाप्तमवाप्तव्यं वर्त एव च कर्मणि। वर्ते एव, अहं वर्ते, वर्तते वर्तेते वर्तन्ते वर्तसे वर्तेथे वर्तध्वे वर्ते एव। तत्र एकारस्य अयादेशः तस्य लोपः बहुत्र दृश्यते काव्ये। अन्यदेकं वक्ष्यामि। अन्यत्रापि लोपः दृश्यते। लोप एचोयवायावः इति पदान्ते क्रियते चेत् लोपः भवत्येव, बट द रिवर्स इज नॉट ट्रू। लोपः केवलम् एचोयवायावः इत्येतत् कृत्वा एव भवति इति नास्ति, अन्यत्रापि लोपः भवति। बहु प्रसिद्धतया यत्र विसर्गस्य लोपः इति अस्माभिः क्रियते। अर्जुन उवाच, बहूनां बहुत्र तत्र सन्देहः भवति। अर्जुन उवाच इति अर्जुनः उवाच इति लौकिकदृष्ट्या वयं भेदं वदामः, सन्धिच्छेदं। वस्तुतः पाणिनीयक्रमे यत्र पश्यामः तत्र वस्तुतः अर्जुनय् एव इति भवति। कथम् अर्जुनय् एव इति भवति इति ज्ञातुं विसर्गसन्धिपर्यन्तं प्रतीक्षां कुर्मः। तत्र इदं सूत्रम् अस्ति, अस्माभिः प्रायः मासद्वये अधीयते। तत्र अर्जुनय् एव अथवा उवाच, अर्जुनय् उवाच इति स्थिते अनेनैव लोपशाकल्यस्य इति सूत्रेण यकारस्य लोपः भवति। अर्जुन उवाच, अत्र यान्तवान्तादेशसन्धिः नास्ति। This yakara is not by yantavantadesha sandhi, but still lopashakalya will happen. So lopashakalya does not depend on yantavantadesha. But whenever we apply yantavantadesha at the end of a pada, the conditions set themselves so that lopashakalya will always happen. Okay. So Arjuna uvacha ityatrapi लोपशाकल्यस्य इत्यनेन यकारलोपः अस्ति। तत्र यकारः कथमागतः, तत्र कानि सूत्राणि इति सर्वम् अग्रे पठिष्यामः। तदपेक्षया बहु मुख्यः प्रश्नः, अहं प्रश्नान् न दृष्टवती, प्रायः तत्र बहुभिः पृष्टं स्यात् इति मन्ये। किमर्थम् अत्र सर्वत्र अग्रे सन्धिः न कृतः? यथा योत्स्य इति अ प्लस् इ, योत्स्येति इति गुणसन्धिः, वर्त एव अ प्लस् ए ऐ वर्त इव वृद्धिसन्धिः। कोऽपि सन्धिः सर्वत्र अस्माभिः किं कृतं? यकारलोपं कृत्वा पृथक् पृथक् एव स्थापितं। कुत्रापि सन्धिः न कृतः, न करणीयः। किमर्थं न करणीयः इति अग्रिमवर्गे पश्यामः। अति मुख्यः पाणिनीयव्याकरणे अत्यन्तं I don't know what to say. It's one of the most brilliant constructs of Panini. अद्यापि प्रायः 15 वर्षेभ्यः मया व्याकरणम् अधीयते। अद्यापि तस्य असिद्धम् इति यद् वदामः अथवा पूर्वत्र सिद्धं त्रिपादी, तस्य संरचना यथा कृता अस्ति तत्तु निश्चयेन आश्चर्यं जनयति. It is purely the work of a genius. So we will see about that in the next class. किमर्थम् अत्र सन्धिः न भवति, तत्र किं कारणं, कथम् अष्टाध्याय्याः संरचना अस्ति इति. So अग्रिमवर्गः बहु मुख्यः. Please don't miss if possible, and please revise what we have studied, especially today's class, so that you are ready to understand and appreciate one of the most beautiful things that the human brain can think of. It's extremely nice of how it has been constructed in Ashtadhyayi. Okay. अद्यतन गृहकार्यं तु सरलमेव. सन्धेः योजनं
पृथक्करणं तत्र यत्र सम्भवः अस्ति तत्र लोपशाकल्यस्य इति कृत्वा रूपद्वयं लेखनीयं. सो यू हैव टू अनलैज कुत्र पदान्तं कुत्र पदान्तं न इति ज्ञातव्यं. तत्र उत्तरपदं पश्यामः चेत् तत् पृथक् पदं चेत् सो आगच्छन्ति इति पदम् एव इति पदं तत्र रूपद्वयं भवति. अनीयम् इति पृथक् पदं नास्ति, ए इति पृथक् पदं नास्ति, तर्हि तत्र रूपद्वयं न भवति. So you have to understand where it is padanta, where it is not. तद्दृष्ट्वा यत्र रूपद्वयं भवति तत्र रूपद्वयं लेखनीयम्. सन्धिच्छेदे तु किञ्चित् किम् you have to think a bit before doing also, kintu abhyasena siddhyati. Okay, try it out. So it is more challenging than normal sandhis to see where there has been lopa etc. Kintu tadarthameva asmabhihi shastrasya adhyayanam kriyate. Prathamavaram klishtam chedapi agre sulabhan bhavatyeva. So it is a standard thing in shastra. Prathamavaram shravanena सर्वं नावगम्यते. शास्त्रे सर्वदा एकः पाठः बहुभिः श्रोतव्यं बहुधा श्रोतव्यम् इति अस्ति. अतः पुनः शृण्वन्तु तदा अभ्यासः भवति. येनाक्षरसमाम्नायमधिगम्य महेश्वरात् कृत्स्नं व्याकरणं प्रोक्तं तस्मै पाणिनये नमः. वाक्यकारं वररुचिं भाष्यकारं पतञ्जलिं पाणिनिं सूत्रकारं च प्रणतोऽस्मि मुनित्रयं. नत्वा सरस्वतीं देवीं शुद्धां गुण्यां करोम्यहं पाणिनीयप्रवेशाय लघुसिद्धान्तकौमुदीम्. Bhagini, this it must be helping in this Guru Laghu, right? In the Chandas? It is possible that it helps, but not necessarily everywhere. For example, in this case, say whether I say Yotsya Iti or Yotsya Iti, the Laghu Guru is the same. As in, it is still Laghu and it is still Guru. It does not everywhere affect it, but the Lopa form is preferred. Okay. So even here, Varta Yeva or Varta Eva, it does not always affect. Sometimes it might, but not always it affects the Chandas per se. But definite preference in the language for forms where there has been Lopa.